सुभाषितं यथा चित्तं तथा वाच यथा वाचस्तथा क्रिया चित्ते वाचि क्रियायाञ्च साधूनामेकरूपता। पदच्छेदः यथा चित्तं तथा वाचः यथा वाचः तथा क्रिया चित्ते वाचि क्रियायां च साधूनाम् एकरूपता। अन्वयः साधूनां यथा चित्तं तथा वाचः यथा वाचः तथा क्रिया साधूनां चित्ते वाचि क्रियायां च एकरूपता भवति। भावार्थः यथा चित्तं तथा वाचः यथा वाचः तथा क्रिया एवं चित्ते वाचि क्रियायां च साधूनाम् एकरूपता भवति। मनस्या वाचा कर्मणा च समानता सत्यपालनं विचिन्त्य योग्यं ज्ञात्वा कार्यस्य करणं सज्जनानां स्वभावः भवति। सन्धि क्रियायाम् अधिकं च क्रियाय अधिकम् आम् अधिकं च क्रियाया अधिकं अधिकं च क्रियायां च वर्गः परसवर्णसन्धिः अस्ति। अनुस्वारस्य अनन्तरं वर्गव्यञ्जनानि सन्ति तर्हि अनुस्वारस्य स्थाने तत्तत् वर्गस्य पञ्चमवर्णः आदेशरूपेण आगच्छति। वाचः अधिकं तथा वाचस्तथा। विसर्गसन्धिः विसर्गस्थाने इस् आदेशरूपेण आगच्छति। वाचस्तथा। पदपरिचयः यथा तथा च अव्ययानि। चित्तम् अकारान्तः नपुंसकलिङ्गः प्रथमा एकवचनं। वाचः चकारान्तः स्त्रीलिङ्गः प्रथमा बहुवचनं। क्रिया एकरूपता आकारान्तः स्त्रीलिङ्गः प्रथमा एकवचनं। चित्ते अकारान्तः नपुंसकलिङ्गः सप्तमी एकवचनं। वाची चकारान्तः स्त्रीलिङ्गः सप्तमी एकवचनं। क्रियायाम् आकारान्तः स्त्रीलिङ्गः सप्तमी एकवचनं। साधूनाम् उकारान्तः पुल्लिङ्गशब्दः षष्ठी बहुवचनं। समाप्तम्।